अथ श्री श्री सगुणदर्पणस्तोत्रम्। या सुगन्धास्य नासादिनवद्वाराखिलेन या दुराधर्षा सर्वसस्योदयार्थं या करीषिणी या नित्यपुष्टा सर्वांगैः सौन्दर्यादिगुणैरपि ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम्। मातर्लक्ष्मी नमस्तुभ्यं माधव प्रियमानिनी युवां विश्वस्य पितरा वितरेतर योगिनो समनाकिल मातस्त्वममुना तत योगिनी मम नाथेन देवश्च विमनाश्च न सत्त्वयि त्वं वेदमानिनि वेदवेद्यः किल सते प्रियः त्वं मूलप्रकृतिर्देवी सचादिपुरुषः किल यस्त्वामुरसि दत्तेऽम्बकौस्तुभद्युतिभासिते सत्त्वां नैवाच्युतः सर्वस्यात्यये सत्यपित्यजेत् देवि त्वं ललनारत्नं देवोऽसौ पुरुषोत्तमः युवां युवानौ सततं युवयोर्नवयोऽधिकः त्वं पद्मिनी पद्मवक्त्रा पद्माक्षी पद्मविस्तरा पद्मद्वयधरा पद्मकोशोद्यत्स्तनशोभना पद्महस्ता पद्मपादा पद्मनाभमनःप्रिया पद्मोद्धवस्य जननी पद्माचवरवर्णिनी अम्बां पीताम्बरश्रोणीं लम्बालकलसन्मुखीं बिम्बाधरोष्टीं कस्तूरिजम्बालतिलकां भजे। रत्नोद्दीप्तसुमाङ्गल्यसूत्रावृतशिरोधरां कुण्डलप्रभयोद्दण्डगण्डमण्डलमण्डितां कुचकञ्चुकसञ्चारिहारनिष्कमनोहरां काञ्चीकिङ्किणिमञ्जीरकङ्कणाद्यैरलङ्कृताम् सुवर्णमण्टपे रत्नचित्रसिंहासनोत्तमे नमामि हरिणासाकमिन्दिरां कृतमन्दिरां ब्रह्माद्या विबुधश्रेष्ठा ब्रह्माण्याद्यासुराङ्गनाः यां पूजयन्ते सेवन्ते सा मां पातुरमा सदा। सर्वालङ्कारभरितो सर्वज्ञो सर्वसद्गुणो सर्वादि सर्वभक्तौघ सर्व सर्वस्वदायकौ सुमुखौ सुन्दरतरौ सुनासौ सुखचित्तनु सुराराधितपादाब्जौ
रमानारायणोऽस्तु चतुष्कपर्दाया देवी चतुरास्यादिभिस्तुता चतुर्वेदोदितगुणा चतुर्मूर्ते हरिप्रिया घृतप्रतीकान्तान् नित्यं घृतपूर्णान्नदायिनीं यथेष्टवित्तदात्रीं च नतोऽस्मि अभयदां श्रियम् वादिराजेन रचितं श्रीश्रीशगुणदर्पणम् इमं स्तवं पठन्मर्त्य श्रीमान् स्यान् नात्र संशयः इमं स्तवं पठन्मर्त्यः श्रीमान् स्यान् नात्र संशयः इमं स्तवं पठन्मर्त्यः श्रीमान् स्यान् नात्र संशयः इति श्रीवादिराजयति कृतम् श्रीश्रीशगुणदर्पणस्तोत्रम् सम्पूर्णम्।